श्रीमद् वाल्मीकिरामायणं युद्धकाण्डं चतुःपञ्चाशः सर्गः। स्ववलस्य च गातेन अङ्गदस्य बलेन च राक्षसः क्रोधमाविष्टो वज्रदंश्रो महाबलः विस्फार्य च धनुर्घोरम् अशक्राशनिसमप्रभम् वानराणामनीकानि प्राकीरच्छरव वृष्टिभिः राक्षसाश्चापि मुख्यास्ते रतैश्च समवस्थिताः नानाप्रहरणाशूरा प्रायुध्यन्त तदारणे वानराणां च शूरास्तु ते सर्वे प्लवगर्षभाः अयुध्यन्तशिलाहस्ता समवेता समन्ततः तत्र युधसहस्राणि तस्मिन्नायोधने भृशं राक्षसा कपिमुख्येषु पातयाञ्चक्रिरे तदा वानराश्चैव रक्षस्सु गिरिवृक्षान् महाशिलाः प्रवीरा पातयामासु मत्तवारणसन्निभाः शूरानां युध्यमानानां समेरश्वनिवर्तिमान् वर्तिनां तद्राक्षसगणानां च सुयुद्धं समवर्तत अभग्नशिरसः केचित् छिन्नैः पादैश्च बाहुभिः शस्त्रैर अर्तितद्देहास्तु रुधिरेण समुक्षिताः हरयो राक्षसाश्चैव शेरते गां समाश्रिताः खड्गगृध्रबलाढ्याश्च गोमायुकुलसङ्कुलाः कबन्धानि समुत्तिपेतुर्भीरूणां भीषणानि वै भुजपानि शिरश्चिन्ना छिन्नकायाश्च भूतले वानरा राक्षसाश्चापि निपेतुस्तत्र भूतले ततो वानरसैन्येन हन्यमानां निशाचरम् प्राभञ्जतबलं सर्वं वज्रदंश्रस्य पश्यतः राक्षसान् भयवित्रस्तान् हन्यमानान् प्लवङ्गमैः दृष्ट्वा स रोषतां राक्षो वज्रदंश्रः प्रतापवान् प्रविवेश धनुष्पाणि स्त्रासयन् हरिवाहिनीम् शरैर्विदारयामास खड्गपत्रैरजिह्मरैः शरैर्विदारयामास खड्गपत्रैरजिह्मगैः विभेदवानरांस्तत्र सप्ताष्टौ नव पञ्च च विव्यादपरमक्रुद्धो वज्रदंशप्रतापवान् त्रस्ता सर्वे हरिगणा शरैः संकृतदेहिनः अङ्गदं सम्प्रदावन्ति प्रजापतिमिव प्रजाः ततो हरिगणान् भग्नान् दृष्ट्वा वालिसुतस्तदा क्रोधेन वज्रदंश्रं तमुदैक्षत वज्रदंश्रोऽङ्गद अङ्गदश्चोभौ वा यो युध्येते परस्परं चेरतु परमक्रुद्धो हरिमत्तजा गजाविव ततशतसहस्रेण हरिपुत्रं महाबलं जगान मर्मदेशेषु शरैरग्निशिकोपमैः रुधिरोक्षित सर्वाङ्गो वालिसूनुर्महाबलः चिक्षेप वज्रदंश्राय वृक्षं भीमपराक्रमः दृष्ट्वा पतन्तं तं वृक्षमसम्भ्रान्तश्च राक्षसः चिच्छेद बहुधा सोऽपि मतितः प्राप तद्भुवि तं दृष्ट्वा वज्रदंश्रं स वज्रदंश्रंस्य
विक्रमं प्लवगर्षभः प्रगृह्य विपुलं शैलं चिक्षेप च ननाद च तप तमापतन्तं दृष्ट्वा स रथादाप्लुत्य वीर्यवान् गदापानिरसम्भ्रान्तः पृथिव्यां समतिष्ठत अङ्गदेन शिला क्षिप्ता गत्वा तुरनमूर्धनि सचक्रक्रु कुबरं साश्वं प्रममाथ रथं तदा ततोऽन्यच्छिच्छिखरं गृह्य विपुलं द्रुमभूषितं वज्रदंष्ट्रस्य शिरसि पातयामास वानरः अभवच्छोणि तोङ्गारी वज्रदंष्ट्रसुमूर्छितः मुहूर्तमभवन् मूढो गदामालिङ्ग्य निःश्वसन् सलब्धसंयोगदया वालिपुत्रमवस्थितं जगान परमक्रुद्धो वक्षोदेशो निशाचरः गदां त्यक्त्वा ततस्तत्र मुष्टियुद्धमकुर्वत अन्योन्यं जघ्नुतुस्तत्र तावुभौ हरिराक्षसौ रुधिरौद्रगारिणौ तौ तु प्रहारै जनितश्रमौ बभूवतु सुविक्रांता अंगारक बुधाविव ततः परमतेजस्वी अंगदः प्लवगर्षभः उत्पाट्य वृक्षं स्थितवान् आसीत् पुष्प फलैर्युतः जग्राह चाशभं चर्म खड्गं च विपुलं शुभम् किंकिनी जाल संचन्नं चर्मणा च परिष्कृतं चित्राश रुचिरान् मार्गांश चेरतु कपि राक्षसै जग्नुतुश्च तदान्योन्यं नर्दन्तौ जयकाङ्क्षिणौ व्रणैः समुत्तैः शोभेतां पुष्पिताविव किङ्क्षुकौ युध्यमानौ परिश्रान्तौ जानुभ्यामवनीं गतौ निमेषान्तरमात्रेण अङ्गतः कपि कुञ्जरः उदतिष्ठत दीप्ताक्षौ दण्डाहत इवोरघः निर्मलेन सुधोतेन खड्गेनास्य महच्छिरः जगान वज्रदंष्ट्रस्य वालिसूनुर्महाबलः रुधिरोक्षितगात्रस्य बभूव पतितं द्विधा तच्च तस्य परीताक्षं शुभं खड्गहतं शिरः वज्रदंश्रं हतं दृष्ट्वा राक्षसा भयमोहिताः त्रस्ता ह्यभ्यद्रवलङ्कां वद्यमाना प्लवङ्गमैः विपन्नवदनादीना हिया किञ्चिद् वाङ्मुखाः निहत्य तं वज्रधर प्रतापवान् सवाली सूनु कपि सैन्य मध्ये जगामहर्षं महिता महाबलः सहस्रनेत्र त्रिदिशैरिवावृतः इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे चतुष्पञ्चाशः सर्गः।